नमस्काराः। स्वागतमत्र भवतां समेषाम् ई-संस्कृतपाठशालायाम्। अहमस्मि ललितकुमार त्रिपाठी, राष्ट्रीयसंस्कृतसंस्थानस्य इलाहाबादस्थिते गङ्गानाथझा-परिसरे व्याकरणविभागे आचार्यः। अद्य वयं द्वितीयाविभक्तेः द्वितीयं पाठम् अध्येष्यामः। अस्मिन् पाठे अस्माभिः गतिबुद्धिप्रत्यवसानार्थ शब्दकर्म-कर्मकाणाम् अणिकर्ता सरणौ इति सूत्रस्य विस्तरेण अध्ययनं विधास्यते। अपि च अस्मिन् पाठे अस्माभिः अन्यानि अपि कतिचन सूत्राणि अध्येष्यन्ते, यथा अधिशिंस्थासां कर्म, अभिनिविशश्च, ऋक्रोरनन्तरस्याम् इत्यादीनि। अस्माभिः द्वितीयाविभक्त्यर्थविषये एतदधीतं यत् कारक-कारकेतरभेदेन द्वितीयायाः द्वौ भेदौ कर्तुं शक्येते। कारकद्वितीया अपि च कारकेतरद्वितीया। कारकद्वितीयायाम् अस्माभिः कर्तुरीप्सितमं कर्म तथा युक्तं चानीप्सितम् अकथितं चेति सूत्राणि अधीतानि। वयं जानीमः यत् ईप्सित भिन्नरूपेण कर्म द्विविधं वर्तते। कर्तुरीप्सितमं कर्म इति सूत्रेण बोधितं कर्म ईप्सितं कर्म वर्तते, तथा युक्तं चानीप्सितम् इति सूत्रेण बोधितं कर्म औदासीन्येन प्राप्यम् अपि च कर्तुरनीप्सितं कर्म वर्तते। अकथितं चेति सूत्रेण बोधितं ईप्सित भिन्नं संज्ञान्तरैः अनाख्यातं कर्म भवति। अन्यपूर्वकं कर्म तावत् अधिशिंस्थासां कर्म, अभिनिविशश्च इत्यादि सूत्रबोधितं कर्म भवति, यद्वयम् अग्रे अध्येष्यामः। ईप्सित कर्मणः एकम् अन्यदपि विधायकं सूत्रं वर्तते। तच्चास्ति गतिबुद्धिप्रत्यवसानार्थ शब्दकर्मा-कर्मकाणाम् अणिकर्ता सरणौ। सम्प्रति वयम् अस्य सूत्रस्य तत्रस्थवार्तिकानां च अध्ययनं करिष्यामः। गतिबुद्धिप्रत्यवसानार्थ शब्दकर्मा-कर्मकाणाम् अणिकर्ता सरणौ। गत्याद्यर्थानां शब्दकर्मणाम् अकर्मणां च अणौ यः कर्ता स अणौ कर्म स्यात्। शत्रून् अगमयत् स्वर्गं, वेदार्थं स्वान् अवेदयत्, आशयच्चामृतं देवान्, वेदम् अध्यापयद् विधिम्। गति इत्यादि किं पाचयति ओदनं देवदत्तेन। अण्यन्तानां किं गमयति देवदत्तो यज्ञदत्तं तम् अपरः प्रयुङ्क्ते। गमयति देवदत्तेन यज्ञदत्तं विष्णुमित्रः। पञ्चपदमिदं संज्ञासूत्रम्। गतिबुद्धिप्रत्यवसानार्थ शब्दकर्मा-कर्मकाणाम् इति षष्ठी बहुवचनान्तम्। अणि इति लुप्तसप्तम्यन्तम्। कर्ता इति प्रथमैकवचनान्तं। स इति प्रथमैकवचनान्तम्। अणौ सप्तम्येकवचनान्तं पदम्। गतिश्च बुद्धिश्च प्रत्यवसानं च गतिबुद्धिप्रत्यवसानानि। गतिबुद्धिप्रत्यवसानानि अर्थाः येषां ते गतिबुद्धिप्रत्यवसानार्थाः द्वन्द्वगर्भो बहुव्रीहिः। शब्दः कर्म येषां ते शब्दकर्माणः। बहुव्रीहिसमासः। अविद्यमानं कर्म येषां ते अकर्मकाः। बहुव्रीहिसमासः। उभयत्र कर्मशब्दः कर्मकारकपरः। गतिबुद्धिप्रत्यवसानार्थाश्च शब्दकर्माणश्च अकर्मकाश्च गतिबुद्धिप्रत्यवसानार्थ शब्दकर्मा-कर्मकाः। तेषां गतिबुद्धिप्रत्यवसानार्थ शब्दकर्मा-कर्मकाणां न अणि अणि तस्मिन् अणि लुप्तसप्तम्यन्तं पदम्। नैतत्पुरुषसमासः। कारके इति अधिक्रियते, कर्म इति च अनुवर्तते। गत्यर्थकानां, बुद्ध्यर्थकानां, भक्षणार्थकानां, शब्दकर्मणाम् अकर्मकाणां च यः अणौ अनुत्पन्ने सति शुद्धधातुवाच्यां क्रियां प्रति कर्ता स ण्यन्तधातुवाच्यां प्रयोजकव्यापारात्मिकां क्रियां प्रति कर्मसंज्ञः भवति। यथा शत्रून् अगमयत् स्वर्गं, वेदार्थं स्वान् अवेदयत्, आशयच्चामृतं देवान्, वेदमध्यापयद् विधिम्। आशयत् सलिले पृथ्वीं यः स मे श्रीहरिर्गतिः। यः शत्रून् स्वर्गम् अगमयत्, स्वान् वेदार्थम् अवेदयत्, देवान् अमृतम् आशयत्, विधिं वेदम् अध्यापयत्, सलिले पृथ्वीम् आशयत्, स हरिः मे गतिः इत्यन्वयः। अस्मिन् उदाहरणश्लोके शत्रून् अगमयत् स्वर्गम् इति गत्यर्थकस्य उदाहरणम्। शत्रवः स्वर्गम् अगच्छन्, तान् हरिः प्रैरयत्, हरिः शत्रून् स्वर्गम् अगमयत्। अत्र गम धातोः अणौ शत्रवः गमनक्रियां प्रति कर्तारः। स्वर्गः कर्म,
णौ तु हरिः प्रयोजकव्यापाररूपायाः क्रियायाः कर्ता, शत्रवः प्रयोज्यकर्तारः। अत्र अनेन सूत्रेण शत्रूणां कर्मसंज्ञा भवति। वेदार्थं स्वान् अवेदयत् इति बुद्ध्यर्थकस्य उदाहरणम्। अत्र स्वशब्दः आत्मीयपरः। स्वे वेदार्थम् अविदुः तान् हरिः प्रैरयत् इति हरिः स्वान् वेदार्थम् अवेदयत्। अत्र स्वेषां प्रयोज्यकर्तॄणां कर्मत्वम् आशयच्चामृतं देवान् इति प्रत्यवसानार्थस्य उदाहरणम्। प्रत्यवसानं भक्षणं। देवाः अमृतम् आश्नन् तान् हरिः प्रैरयत् इति हरिः देवान् अमृतम् आशयत्। वेदम् अध्यापयत् विधिं। शब्दकर्मणः उदाहरणमिदं। विधिः वेदम् अध्येत तं हरिः प्रैरयत्। हरिः विधिं वेदम् अध्यापयत्। अत्र प्रयोज्यकर्तुः विधेः कर्मत्वम्। आसयत् सलिले पृथिवीम्। अकर्मकस्य धातोरुदाहरणमेतत्। सलिले पृथिवी आस्त तां हरिः प्रैरयत् इति हरिः सलिले पृथिवीम् आसयत्। अत्र पृथिव्याः प्रयोज्यकर्त्र्याः कर्मत्वम्। सम्प्रति वयम् अस्य सूत्रस्य विधित्वं नियमार्थत्वं वा इति विचारं कुर्मः। अस्य सूत्रस्य कर्मसंज्ञाविधायकत्वं कर्मसंज्ञानियामकत्वं वा इति पक्षद्वयं वैयाकरणसिद्धान्तकौमुदीटीकासु विचारितं वर्तते। तदपि अस्माभिः अवश्यं ज्ञेयं। तत्र प्रथमं कर्मसंज्ञाविधायकत्वपक्षं विचारयामः। गतिबुद्धि इति सूत्रस्य कर्मसंज्ञाविधायकत्वपक्षे त्रयः हेतवः लभ्यन्ते। परत्वाद्, अन्तरङ्गत्वाद्, उपजीव्यतया अपि च प्रयोज्यस्यास्तु कर्तृत्वं गत्यादेर्विधितोचिता इति कारिकायां परत्वात्, अन्तरङ्गत्वात्, उपजीव्यतया गतिबुद्धि इति सूत्रं विधिसूत्रं वर्तते इति पक्षः सिद्धान्तितः वर्तते। सर्वप्रथमं परत्वाद् इति हेतुं विचारयामः। ण्यर्थं प्रति कर्मत्वं बाधित्वा प्रकृत्यर्थं प्रति कर्तृत्वं परत्वात् सिद्धम्। उदाहरणार्थं गम धातोः णिच् प्रत्यये कृते गमि इति धातोः अर्थः उत्तरदेशसंयोगानुकूलव्यापारः प्रयोज्ये कर्तरि अस्ति। तदनुकूल प्रेरणारूपः व्यापारः प्रयोजके कर्तरि वर्तते। उत्तरदेशसंयोगानुकूलव्यापारानुकूलः यः णिजर्थः प्रेरणात्मकः व्यापारः तस्य व्यापारस्य फलं तावत् प्रयोज्यकर्तुः व्यापारः वर्तते। णिजर्थव्यापारप्रयोज्यं यत् उत्तरदेशसंयोगानुकूलव्यापारात्मकं फलं तस्य आश्रयः प्रयोज्यकर्ता वर्तते। तस्य कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मत्वं प्राप्तम्। उत्तरदेशसंयोगानुकूलव्यापाराश्रयत्वात् प्रयोज्यकर्तुः कर्तृसंज्ञा अपि प्राप्ता। अस्यां स्थितौ विप्रच्छेदे परं कार्यम् इति सूत्रेण परत्वात् कर्तृसंज्ञा प्रबला। अतः गत्याद्यर्थानां धातूनां प्रयोज्यकर्तुः कर्मसंज्ञाविधानार्थम् इदं सूत्रं वर्तते इति। अन्तरङ्गत्वाच्चापि गतिबुद्धिप्रत्यवसानार्थेति सूत्रस्य विधिता सिद्ध्यति। कर्तृसंज्ञासापेक्ष णिच् प्रत्ययसापेक्षत्वं कर्मसंज्ञायाः इति अधिकसापेक्षतया तस्याः बहिरङ्गता कर्तृसंज्ञायाश्च अन्तरङ्गता वर्तते। एवं उपजीव्यापि कर्तृसंज्ञा तथा ही स्वकारकविशिष्टा ही क्रिया णिजर्थेन सम्पद्यते। हेतुमति णिज् विधानात् कर्तृप्रयोजकस्य हेतुत्वात् प्रयोजककर्तुः कर्तृसंज्ञाविरहे तत्प्रयोजकस्य हेतुसंज्ञायाः अभावात् णिचो अनुपपत्तेः। एवं च कर्तृसंज्ञाम् उपजीव्य कर्मसंज्ञा प्रवर्तते। णिचि सत्येव तत्प्रकृतिधात्वर्थस्य फलत्वम् आदाय तदाश्रयस्य कर्मसंज्ञा। णिच् तु हेतुसंज्ञाम् उपजीव्य प्रवर्तते। हेतुसंज्ञा कर्तृसंज्ञाम् उपजीव्य प्रवर्तते। अतः परम्परया कर्मसंज्ञोपजीव्यत्वं कर्तृसंज्ञायाः वर्तते। एवं च त्रिभिः हेतुभिः णिजर्थं प्रति कर्मत्वापेक्षया प्रयोज्यकर्तुः कर्तृसंज्ञायाः प्राबल्यम्। अतः गतिबुद्ध्यादौ प्रयोज्यकर्तुः कर्मसंज्ञार्थम् इदं सूत्रं विधीयते इति अस्य सूत्रस्य कर्मसंज्ञाविधायकत्वपक्षः आयाति। सम्प्रति कर्मसंज्ञानियामकत्वपक्षं विचारयामः। णिजर्थस्य शाब्दं प्राधान्यम् अथ च अन्यानधीनत्वलक्षणम् आर्थप्राधान्यम् आदाय प्रधानानुरोधिन्याः कर्मसंज्ञायाः प्राबल्यात् विप्रच्छेद एव नास्ति
अतः परत्वात् कर्तृत्वं प्रबलमिति वक्तुम् अशक्यम्। एवमेव अन्तरङ्गत्वम् उपजीव्यत्वमपि प्रधानं प्रति प्राबल्यं न प्रयोजयतः। अतः णिजर्थं प्रति प्रधानानुरोधिन्याः कर्मसंज्ञायाः प्राबल्यात् णिजर्थं प्रति प्रयोज्यकर्तुः कर्मसंज्ञा प्राप्तैव पुनः गत्यादिप्रयोगे प्रयोज्यकर्तुः कर्मसंज्ञाविधानं नियमार्थम् इति नियमपक्षः। अत्र एतद् अवधेयं यत् शेषित्वलक्षणम् आर्थप्राधान्यं प्रयोज्यगतकर्तृत्वस्यैव वर्तते। अतः णिजर्थस्य शाब्दं प्राधान्यम् अथवा अन्यानधीनत्वलक्षणम् आर्थं प्राधान्यम् आदाय नियमपक्षः प्रतिपादितः वर्तते। भट्टोजीदीक्षितः उभयपक्षेपि समः दृश्यते। नागेशभट्टस्तु नियमपक्षम् एव समर्थयते। शत्रूणां कर्मसंज्ञायां स्वर्गस्य कर्तुः ईप्सितमत्वाभावात् कथं कर्मत्वम् इति विचारः क्रियते। अत्रेदं विचारणीयं यत् शत्रून् अगम्यत् स्वर्गम् इत्यादौ प्रयोज्यकर्तुः गतिबुद्धीति सूत्रेण कर्मसंज्ञायां तस्य कर्तृत्वाभावात् स्वर्गादीनां कर्तुरीप्सितमत्वाभावात् कर्मसंज्ञा कथं भवेत्? यतः स्वर्गादयः शत्रूणाम् ईप्सिततमाः। शत्रवः सम्प्रति कर्मसंज्ञकाः न तु कर्तृसंज्ञकाः। अतः कथमत्र स्वर्गस्य कर्मसंज्ञा इति प्रश्नः। अस्य प्रश्नस्य द्विधा समाधानं वर्तते। अत्र केचन एवं प्रतिपादयन्ति यत् गतिबुद्धीति सूत्रेण क्रियमाणस्य कर्मत्वस्य बहिरङ्गत्वेन ततः पूर्वमेव धात्वर्थव्यापारप्रयुक्तं कर्मत्वं स्वर्गस्य अस्तीति नास्ति कोऽपि दोषः। अन्ये तु कर्तुरीप्सितमम् इत्यत्र कर्तृग्रहणं स्वतन्त्रस्य उपलक्षणं। स्वातन्त्र्यं च धातुपात्तव्यापाराश्रयत्वम् एव तच्च प्रयोजकसन्निधानेऽपि प्रयोज्यस्य स्वक्रियां प्रति वर्तते एव। अतः न कोऽपि दोषः। गति इत्यादि किं पाचयति ओदनं देवदत्तेन। गतिबुद्धीति सूत्रे गत्यादीनां धातूनाम् उल्लेखः किमर्थं क्रियते? अणिकर्ता स्वर्णौ इत्येव सूत्रम् अस्ति। तेन अनन्तावस्थायाः कर्तुः अनन्तावस्थायां कर्मसंज्ञा सिद्ध्यत्येव इति प्रश्नस्य आशयः वर्तते। तस्येदं समाधानं यदि गतिबुद्धीति सूत्रे धातूनाम् उल्लेखः न कृतः स्यात् तर्हि अन्येषामपि धातूनाम् अनन्तावस्थायाः कर्तुः अनन्तावस्थायां कर्मत्वं स्यात्। यथा सूत्रे पच धातोः प्रयोगः नास्ति। यज्ञदत्तः पाचयति ओदनं देवदत्तेन इत्येवं प्रयोगः भवति। यदि सर्वेषामेव धातूनाम् अनन्तकर्तुः अनेन कर्मत्वं विधीयेत तदा यज्ञदत्तः पाचयति ओदनं देवदत्तम् इति अनिष्टः प्रयोगः स्यात्। अतः सूत्रे गतिबुद्धीतिरूपेण धातवः सङ्गृहीतव्याः येषां प्रयोज्यकर्तुः कर्मत्वम् इष्टम्। अनन्तानां किं गमयति देवदत्तो यज्ञदत्तं तम् अपरः प्रयुङ्क्ते। गमयति देवदत्तेन यज्ञदत्तं विष्णुमित्रः। गतिबुद्धीति सूत्रे अणि इति किमर्थम्? गतिबुद्धिप्रत्यवसानार्थशब्दकर्मा कर्मकाणां कर्ता अणौ इत्येव सूत्रम् अस्ति। तथा च प्रयोज्यक्रियाकर्तुः णौ कर्मत्वं स्वतः भविष्यत्येव। किमर्थम् अणि इत्यस्य ग्रहणम् इति प्रश्नः। अस्य इदमुत्तरं यदि सूत्रे अणि इति ग्रहणं न स्यात् तदा यदा अण्यन्तधातोः पुनः णिज् विधीयते तदा तत्र द्वौ प्रयोज्यकर्तारौ भवतः। एकः अण्यन्तावस्थायाः प्रयोज्यकर्ता, अपरः अण्यन्तावस्थायाः प्रयोज्यकर्ता। तत्र उभयोः अपि प्रयोज्यकर्त्रोः कर्मसंज्ञा स्यात्। तथा सति अनिष्टः प्रयोगः स्यात्। प्रयोगदृष्ट्या इष्टा तु एतेषां धातूनाम् अण्यन्तकर्तुः एव कर्मसंज्ञा। अतः सूत्रे अणि इत्यस्य ग्रहणं कृतम्। तथा हि गमयति देवदत्तो यज्ञदत्तं तम् अपरः प्रयुङ्क्ते गमयति देवदत्तेन यज्ञदत्तं विष्णुमित्रः इति वाक्यं वर्तते। अत्र यज्ञदत्तः गच्छति, देवदत्तः गन्तुं यज्ञदत्तं प्रेरयति। यज्ञदत्तं प्रेरयितुं विष्णुमित्रः देवदत्तं प्रेरयति। अतः गमयति देवदत्तेन यज्ञदत्तं विष्णुमित्रः इति वाक्यं भवति। अत्र गमधातोः णिचि गमि इति अण्यन्तधातुः सम्पद्यते। तस्मात् पुनः णिचि कृते गमयति इत्यपि
ण्यन्तात् अणिचि रूपं जायते। अत्र प्रेरयितुः प्रेरकः विष्णुमित्रः, गन्तुः प्रेरकः देवदत्तः, गन्ता च यज्ञदत्तः वर्तते। द्वितीयण्यन्तस्य कर्ता विष्णुमित्रः प्रयोजकः कर्ता वर्तते। द्वितीयण्यन्तस्य प्रयोज्यः कर्ता देवदत्तः वर्तते। प्रथमण्यन्तस्य प्रयोज्यः कर्ता गमनक्रियायाः कर्ता यज्ञदत्तः वर्तते। इत्येवम् अत्र द्वौ प्रयोज्यकर्तारौ भवतः। सूत्रे अणि इति ग्रहणेन अनन्तावस्थायाः यः कर्ता यज्ञदत्तः वर्तते सः कर्मसंज्ञां लभते, अतः तस्मात् द्वितीया भवति। द्वितीयण्यन्तस्य यः प्रयोज्यः कर्ता देवदत्तः वर्तते तस्य कर्मसंज्ञा इष्टा नास्ति। सूत्रे अणि इत्यस्य ग्रहणेन तस्य अनन्तावस्थायाः कर्तृत्वाभावात् तस्य कर्मसंज्ञा न भवति, किञ्च तस्य कर्तृत्वं तु वर्तते एव, अतः अत्र द्वौ कर्तारौ सम्पन्नौ। द्वितीयणिजर्थप्रेरणया प्रयोज्यः प्रथमणिजर्थप्रेरणायाः कर्ता, अतः अत्र द्वौ कर्तारौ सम्पन्नौ। गम्यति इत्यत्र कर्तरिलकारेण द्वितीयणिजर्थप्रेरणाकर्तुः विष्णुमित्रस्य कर्तृत्वम् उक्तम्। प्रथमणिजर्थप्रेरणाकर्तुः देवदत्तस्य कर्तृत्वं तु अनुक्तम्, अतः देवदत्तशब्दात् अनुक्ते कर्तरि तृतीया भवति इत्यस्ति आशयः। अस्मिन् सूत्रे नैकानि वार्तिकानि पठितानि सन्ति। निबह्योर्न नाययति वाहयति वा भारं भृत्येन, णीयप्रापणे वः प्रापणे इत्यनयोः ण्यन्तयोः प्रयोज्यकर्तुः गतिबुद्धीति सूत्रेण उक्ता कर्मसंज्ञा न स्यादिति वार्तिकार्थः। नाययति वाहयति वा भारं भृत्येन इति उदाहरणम्। अत्र प्रयोज्यकर्तुः भृत्यस्य णिच् प्रकृत्यर्थं नयनं वहनं च प्रति कर्तुः प्रयोजकव्यापारं प्रति कर्मत्वे निषिद्धे णिच् प्रकृत्यर्थं प्रति कर्तृत्वस्य निर्बाधात् अनुक्ते कर्तरि तृतीया भवति। नाययति वाहयति इत्यत्र तिङा तु प्रयोजककर्तुः कर्तृत्वम् अभिधीयते, अतः तत्र प्रथमा। तथा हि देवदत्तः भृत्येन भारं नाययति वाहयति वा इत्येवं वाक्यं भवति। एवमेव अत्र द्वितीयं वार्तिकं वर्तते नियन्त्रिकर्तृकस्य वहेरनिषेधः। वाहयति रथं वाहान् सूतः इति उदाहरणम्। यदि णीयप्रापणे वः प्रापणे इत्यनयोः धात्वोः कर्ता नियन्ता अर्थात् सूतः भवति तर्हि निवह्योर्न इति निषेधः नैव प्रवर्तते इत्यस्ति वार्तिकस्य अर्थः। एवं सति प्रयोज्यस्य कर्मसंज्ञा भवति। तथा सति वाहयति रथं वाहान् सूतः इत्यत्र वाहानां कर्मसंज्ञा भवति, अतः द्वितीया सिद्ध्यति। अपरं वार्तिकं वर्तते आदिखाद्योर्न आदयति खादयति वा अन्नं वटुना इति उदाहरणम्। अधभक्षणे खादभक्षणे इत्यनयोः प्रयोज्यकर्तुः कर्मसंज्ञा न स्यात् इति वार्तिकार्थः वर्तते। अनयोः प्रत्यवसानार्थतया प्रयोज्यकर्तुः गतिबुद्धीति सूत्रेण कर्मसंज्ञा प्राप्ता, सा अनेन वार्तिकेन निषिद्धा। तथा सति प्रयोज्यकर्तुः कर्तृसंज्ञायाः निर्बाधात् आदयति खादयति वा अन्नं वटुना इति प्रयोगः भवति। अत्र प्रयोज्यकर्तुः वटोः कर्तृत्वस्य अनुक्तत्वात् ततः तृतीया भवति। एवमेव अग्रिमं वार्तिकं वर्तते भक्षेरहिंसार्थस्य न भक्ष्यति अन्नं वटुना इति उदाहरणम्। अहिंसार्थस्य किं भक्ष्यति बलिवरदान सस्यम्। अहिंसार्थकस्य भक्षधातोः प्रयोज्यकर्तुः कर्मसंज्ञा न भवति इति वार्तिकार्थः वर्तते। तेन भक्ष्यति अन्नं वटुना इत्यत्र प्रयोज्यकर्तुः वटोः कर्तृसंज्ञायाः निर्बाधात् अनुक्ते कर्तृतृतीया सिद्ध्यति। हिंसायां तु भक्ष्यति बलिवरदान सस्यम् इत्यत्र सस्यानां जीवत्वात् तस्य भक्षणस्य हिंसात्वात् कर्मसंज्ञायाः अयं निषेधः न प्रवर्तते। तेन बलिवरदान इति प्रयोज्यकर्तुः कर्मसंज्ञायां द्वितीया सिद्ध्यति। अत्रेदं विचारणीयं यद् भक्षधातुस्तु चुरादिगणे पठितः। गतिबुद्धिसूत्रे अनन्तावस्थायाः कर्तुः अनन्तावस्थायां कर्म उच्यते। चुरादिधातवस्तु नित्यं स्वार्थिकण्यन्ताः, अतः तस्य अनन्तावस्थायाः अभावात् गतिबुद्धीति प्राप्तिरेव नास्ति। कथं निषेधः उपपद्यते?
इति तस्य इदं समाधानम्। अत्र निषेधेन ज्ञायते यद् गतिबुद्धीति सूत्रे णिग्रहणेन हेतुमतः एव णिचो विवक्षितत्वं वर्तते, न तु स्वार्थिकणिचः, अतोऽयं निषेधः उपपद्यते। सम्प्रति वयम् अग्रिमं वार्तिकं पठामः। जल्पति प्रभृतीनाम् उपसंख्यानम्। जल्पयति भाषयति वा धर्मं पुत्रं देवदत्तः इति उदाहरणम्। एतेषाम् अनन्तावस्थायाः यः कर्ता स अणौ कर्मसंज्ञः भवति इति वार्तिकार्थः वर्तते। तेन जल्पयति भाषयति वा धर्मं पुत्रं देवदत्तः इत्यत्र प्रयोज्यकर्तुः पुत्रस्य कर्मसंज्ञायां ततः द्वितीया सिद्ध्यति। पुत्रः धर्मं जल्पति भाषते वा तं पिता प्रेरयति। पिता पुत्रं धर्मं जल्पयति भाषयति वा। दृशेश्च दर्शयति हरिं भक्तान् सूत्रे ज्ञानसामान्यार्थानामेव ग्रहणं न तु तद्विशेषार्थानाम् इत्यनेन ज्ञाप्यते। तेन स्मरति जिघ्रति इत्यादीनां न। स्मारयति घ्रापयति वा देवदत्तेन। दृशिर्प्रेक्षणे अस्यापि अणौ यः कर्ता स अणौ कर्म स्यात् इति वक्तव्यम् इत्यर्थः वर्तते दृशेश्च इति वार्तिकस्य। दर्शयति हरिं भक्तान् इति उदाहरणम्। हरिं भक्ताः पश्यन्ति तं गुरुः प्रेरयति इत्यर्थः। अत्र इयं जिज्ञासा समुदेति यद् दृशिर्धातुः ज्ञानविशेषार्थकः एव वर्तते। गतिबुद्धीति सूत्रे बुद्ध्यर्थकधातोः ग्रहणेनैव सिद्धे किमर्थं वार्तिकम्? तत्समाधाने उच्यते यदस्य वार्तिकस्य करणादेव एवं ज्ञायते यद् गतिबुद्धीति सूत्रे ज्ञानसामान्यार्थानामेव ग्रहणं न तु तद्विशेषार्थानां। तेन स्मरति जिघ्रति इत्यादीनां ण्यन्ते प्रयोज्यकर्तुः कर्मसंज्ञा न भवति। अतः स्मारयति घ्रापयति वा देवदत्तेन इत्येवं प्रयोगः भवति। शब्दायतेर्न धात्वर्थसंगृहीतकर्मत्वेन अकर्मकत्वात् प्राप्तिः। उदाहरणं शब्दायति देवदत्तेन। शब्दाय इति किङन्तधातोः अणौ यः कर्ता स अणौ कर्म न इत्यर्थः। शब्दायते देवदत्तः तं यज्ञदत्तः प्रेरयति। यज्ञदत्तः देवदत्तेन शब्दायति इति उदाहरणम्। सिद्धान्तकौमुद्यां विचारितं यत् येषां देशकालादिभिन्नं कर्म न सम्भवति ते अत्र अकर्मकाः, न तु अविवक्षितकर्माणोऽपि। तेन मासम् आसयति देवदत्तम् इत्यादौ कर्मत्वं भवत्येव। देवदत्तेन पाचयति इत्यादौ तु न। अस्य अयं भावः। देवदत्तः मासम् आस्ते तं यज्ञदत्तः आसयति। देवदत्तः यज्ञदत्तं मासम् आसयति। अत्र मासस्य कालाद्धनोरत्यन्तसंयोगे इत्यनेन कर्मसंज्ञा वर्तते। तथापि तस्य अकर्मकत्वेन गत्यादिसूत्रेण ग्रहणम्। अतः तस्मात् णिचि तस्य प्रयोज्यकर्तुः कर्मसंज्ञा सिद्ध्यति। देशकालयोः कर्मत्वेपि अन्यकर्मणः असम्भवे अत्र अकर्मकत्वं बोध्यम्। अतः कर्मणो अविवक्षया यद् अकर्मकत्वं भवति तदत्र अकर्मकत्वेन न परिगण्यते। तेन पाचयति देवदत्तेन यज्ञदत्तः इत्यादौ कर्मणः अविवक्षयापि अकर्मकत्वाभावात् अत्र अकर्मकत्वेन न ग्रहणम्। अतः अत्र प्रयोज्यकर्तुः देवदत्तस्य कर्मसंज्ञा न भवति। हृक्रोरण्यतरस्यां हृक्रोरणौ यः कर्ता स अणौ वा कर्म स्यात्। हारयति कारयति वा भृत्यं भृत्येन वा कटम्। द्विपदमिदं संज्ञासूत्रम्। हृक्रोः इति षष्ठी द्विवचनान्तम्, अन्यतरस्याम् इति अव्ययपदम्। हा च का च हृकरौ तयोः हृक्रोः द्वन्द्वसमासः कारके इति अधिक्रियते। अणि यः कर्ता स अणौ कर्म इति अनुवर्तन्ते। सम्प्रति वयं सूत्रार्थं विचारयामः। हृधातोः क्रिधातोश्च प्रयोगे अणन्तावस्थायाः कर्तुः अणन्तावस्थायां कर्मसंज्ञा विकल्पेन भवति। पक्षे कर्तृसंज्ञा निर्बाधा अस्ति एव। यथा यज्ञदत्तः भृत्येन कटं हारयति यद्वा यज्ञदत्तः भृत्यं कटं हारयति। एवमेव यज्ञदत्तः भृत्येन कटं कारयति यद्वा यज्ञदत्तः भृत्यं कटं कारयति। उभयत्र विभाषा इयम्। अभ्यवपूर्वस्य हरतेः भक्षणार्थकत्वात्
विकारार्थकस्य करोतेश्च अकर्मकत्वात् गतिबुद्धि इत्यादिना अणौ कर्तुः णौ कर्मत्वे प्राप्ते अर्थान्तरे च अनयोः सकर्मकत्वात् अप्राप्ते प्राप्ता प्राप्तात्मिका उभयत्र विभाषेयम्। हरति करोति वा कटं भृत्यः इति अनन्तावस्थायां भृत्यः कर्ता स एव अनन्तावस्थायां कर्मसंज्ञां प्राप्नोति। अस्मिन् उदाहरणे गतिबुद्धि इति सूत्रात् प्रयोज्यकर्तुः भृत्यस्य कर्मसंज्ञा अप्राप्ता अनेन विकल्पेन विधीयते। अर्थान्तरे तु प्राप्तविभाषा। यथा गावः तृणम् अभ्यवहरन्ति, देवदत्तः गोभिः तृणम् अभ्यवहारयति, यद्वा देवदत्तः गाः अभ्यवहारयति। एवमेव सैन्धवा विकुर्वते, देवदत्तः सैन्धवान् विकारयति, देवदत्तः सैन्धवैः विकारयति वा। अत्र एकं वार्तिकम् अपि वर्तते। अभिवादिदृशोरात्मनेपदे वेति वाच्यम्। अभिवादयते दर्शयते देवं भक्तं भक्तेन वा इति उदाहरणम्। हेतुमण्यन्तस्य अभिपूर्वकवद्धातोः दृशिप्रकृतिकण्यन्तस्य च आत्मनेपदिनो अणौ कर्ता अणौ विकल्पेन कर्मसंज्ञः भवति इति वार्तिकस्य अर्थः वर्तते। अभिवदति नमस्करोति देवं भक्तः तं गुरुः प्रेरयति, गुरुः भक्तम् अभिवादयते, गुरुः भक्तेन अभिवादयते इति उभयं भवितुम् अर्हति। अभिवादयते इत्यत्र कर्तृगामिनी क्रियाफले णिचश्च इति सूत्रेण आत्मनेपदं वर्तते। अत्र प्रयोज्यकर्तुः भक्तस्य कर्मत्वविकल्पः। पूर्वसूत्रेण अप्राप्तत्वात् वार्तिकेन अभिवादयतेः प्रयोज्यकर्तरि वैकल्पिकं विधानम् अप्राप्तविभाषा। अभिवादिदृशोः आत्मनेपदे एव अनेन प्रयोज्यकर्तुः कर्मसंज्ञा विधीयते। तेन परस्मैपदे तु अभिवादयति देवं भक्तेन इत्येव भवति। दृशेस्तु णन्ते प्रयोज्यकर्तुः दृशेश्च इति वार्तिकेन नित्ये प्राप्ते विकल्पविधानं प्राप्तविभाषा। भक्तः देवं पश्यति, गुरुः तं प्रेरयति, गुरुः भक्तं देवं दर्शयते, गुरुः भक्तेन देवं दर्शयते इति उभयथापि प्रयोगः भवति। परस्मैपदे तु गुरुः भक्तं देवं दर्शयति इत्येव प्रयोगः। सम्प्रति वयम् अधिशिंस्थासां कर्म इति सूत्रं पठिष्यामः। अधिपूर्वाणाम् येषाम् आधारः कर्म स्यात्, अधिशेते अधितिष्ठति अध्यास्ते वा वैकुण्ठं हरिः। द्विपदमिदं संज्ञासूत्रम्। अधिशिंस्थासाम् इति षष्ठैकवचनान्तं, कर्म इति प्रथमैकवचनान्तं, शीं च स्थाश्च आश्च शींस्थासः द्वन्द्वसमासः। अधिपूर्वाः शींस्थासः अधिशींस्थासः तेषाम् अधिशींस्थासां शाकपार्थिवादित्वात् उत्तरपदलोपः कारके इति अधिक्रियते, आधारः इति अनुवर्तते। अधिपूर्वाणां येषां शींस्थासां यः आधारः तस्य कर्मसंज्ञा भवति इति सूत्रार्थः। अधिकरणसंज्ञापवादोऽयम्। अधितिष्ठति वैकुण्ठं हरिः, अध्यास्ते वा वैकुण्ठं हरिः इति उदाहरणानि। अभिनिमिषश्च इति सूत्रम्। अभिनि इत्येतत् संघात् पूर्वस्य विशतेराधारः कर्म स्यात् इति सूत्रार्थः। अभिनिमिषते सन्मार्गम् इति उदाहरणम्। परिक्रयणे संप्रदानम् इति सूत्रात् इह मण्डूकप्लुत्या अनन्तरस्याम् इति अनुवर्त्य व्यवस्थितविभाषाश्रयणात् क्वचिन्न पापेऽभिनिवेशः। द्विपदमिदं संज्ञासूत्रम्। अभिनिविशः इति षष्ठ्यन्तं, च इति अव्ययम्। अभिश्च निश्च अभिनि अल्पास्तरत्वेन नेह पूर्णिपाते कर्तव्ये विपरीतम् उच्चारणम् ईदृशसंघातविवक्षार्थं कारके इति अधिक्रियते, आधारः कर्म इति अनुवर्तते। अभिनि इत्येतत् समुदायपूर्वस्य विषधातोः आधारस्य कर्मसंज्ञा भवति इति सूत्रार्थः। यथा अभिनिविशते सन्मार्गम्, अभिनि इति संघाताभावे तु कर्मसंज्ञा न भवति। यथा निविशते यदि शूकशिखा पदे। परिक्रयणे संप्रदानम् अनन्तरस्याम् इति सूत्रात् अस्मिन् सूत्रे मण्डूकप्लुत्या अनन्तरस्याम् इति अनुवृत्तेः व्यवस्थितविभाषया क्वचित् नापि भवति, यथा पापेऽभिनिवेशः। अत्र प्रमाणं तावत् एषु अर्थेषु अभिनिविष्टानाम् इति समर्थसूत्रस्थं भाष्यं वर्तते। अत्र एतद् अवधेयं यत् अनन्तरस्याम् इति अनुवृत्त्यापि इदं वैकल्पिकं विधानं नास्ति, अपितु
व्यवस्थित विभाषा इयं वर्तते। कुत्र कर्मसंज्ञा भवति कुत्र नेति रूपेण कर्मसंज्ञा तद अभावपक्षयोः व्यवस्थितत्वात्। इदानीं वयम् उपान्वध्याङ्वसः इति सूत्रं पठामः। उपाधिपूर्वस्य वसतेराधारः कर्म स्यात्। उपवसति अनुवसति अधिवसति आवसति वा वैकुण्ठं हरिः। एकपदमिदं संज्ञासूत्रम्। उपान्वध्याङ्वसः इति षष्ठ्यन्तं पदम्। उपश्च अनुश्च अधिश्च आङ्च उपान्वध्याङ्गः। उपान्वध्याङ् पूर्वः वस् उपान्वध्याङ् वस् तस्य उपान्वध्याङ् वसः। शाकपार्थिवादित्वात् समासः कारके इति अधिक्रियते। कर्म आधारः इति अनुवर्तते। उप अनु अधि आङ् इत्येतत् पूर्वः यः वस् धातुः तस्य आधारः कर्मसंज्ञः भवति। यथा उपवसति वैकुण्ठं हरिः अनुवसति वैकुण्ठं हरिः अधिवसति वैकुण्ठं हरिः आवसति वैकुण्ठं हरिः इति उदाहरणानि। वसनिवासे इति भौवादिकः एकः धातुः। वस आच्छादने इति आदादिकः एकः धातुः। अत्र भौवादिकस्यैव वसनिवासे धातोः ग्रहणम्। अभुक्त्यर्थस्य न वने उपवसति। भोजननिवृत्तिवाचकस्य वसेः आधारः कर्म न इत्यर्थकं वसेरस्यर्थस्य प्रतिषेधः इति वार्तिकम् अत्र अर्थतः उपन्यस्तं वर्तते। एतेन वने उपवसति इत्यत्र आधारभूतस्य वनस्य कर्मसंज्ञा न भवति इति कारकद्वितीयायाः परिशेषः। अस्मिन् पाठे अस्माभिः गतिबुद्धिप्रत्यवसानार्थशब्दकर्मा कर्मकाणाम् अणिकर्ता सरणौ इति सूत्रं विस्तरेण अधीतम्। अस्मिन् सूत्रे अस्माभिः ज्ञातं यत् गत्यर्थक बुद्ध्यर्थक प्रत्यवसानार्थक शब्दकर्मक अकर्मक धातूनां यः अणन्तावस्थायाः कर्ता वर्तते सः अणन्तावस्थायां कर्मसंज्ञां लभते। अस्मिन् सूत्रे एकं श्लोकम् उदाहरणम् अस्माभिः अधीतं। शत्रून् अगमयत् स्वर्गम् इत्यादि रूपेण। अपि च अत समागतानि नैकानि वार्तिकान्यपि अस्माभिः अधीतानि। यथा निवह्योर्न नियन्त्रिकर्तृकस्य बहेरनिषेधः आदिखाद्योर्न भक्ष्येरहिंसार्थस्य न जलपति प्रभृतीनाम् उपसंख्यानं दृश्येश्च इत्यादीनि। ततः परमस्माभिः हृक्रोर्णतरस्याम् उपान्वध्याङ्वसः अधिशिंस्थासां कर्म एतानि सूत्राण्यपि अधीतानि। धन्यवादाः। नमस्काराः।